वाग्यज्ञेन कल्पताम्। ओम ब्रह्मनिरामयाष्टकम्। एवं सर्वश्चिदानन्द आदिमध्यान्तवर्जितः पूर्णम् आत्मप्रकाशं च सोऽहं ब्रह्मनिरामयम् एकमेव निराभासम् अभासं रूपवर्जितम् भावाभावविहीनं च सोऽहं ब्रह्मनिरामयम् निर्गुणं परमं ब्रह्म सच्चिदानन्दमद्वयम् तत्त्वमस्यादिवाक्येन सोऽहं ब्रह्मनिरामयम् एकमेवाद्वितीयं च नामरूपविवर्जितम् एकमेव समं तत्त्वं सोऽहं ब्रह्मनिरामयम् आत्मतत्त्वमयं नित्यम् एकमेवातिनिर्मलम् पूर्णं ब्रह्मनिराभासं सोऽहं ब्रह्मनिरामयम् एकधा बहुधा चैव दृश्यते जलचन्द्रवत् अहमेव निराकारं सोऽहं ब्रह्मनिरामयम् अव्यक्तं च वचोतीतं अखण्डं खण्डवर्जितं निराधारं परं ब्रह्म सोऽहं ब्रह्मनिरामयम् अक्षरं परमं ब्रह्म द्वैताद्वैतविवर्जितं मुनीश्वरहितं तत्त्वं सोऽहं ब्रह्मनिरामयम्। ॐ